देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। देवाः आदौ परमात्मैव मूलकारणं समस्तजगतः इति पूर्वमुक्तं। सृष्टेः तात्पर्यं जगन्नासीत् केवलं ब्रह्मैवासीत्, ब्रह्मणः सकाशादेव जगत् सृष्टम् इति। अनन्तरं सृष्टाः लोकाः कर्मफलभूताः लोकपालाश्च सन्ति। अंद्रे न केवलं लोकवासिनः लोकपालानामपि संसारित्वम् अस्ति इति अत्र प्रतिपाद्यते। न केवलं लोकवासिनः लोकपालाः अपि संसारिणः एव इति अत्र प्रदर्शयितुमिच्छति। तेन किं स्यात् लोकवासात् विरक्तः लोकपालकत्वात् विरक्तः सन् केवलं परमात्मानमेव प्राप्तुमिच्छेदिति। इयं तु उपनिषत्। इतः पूर्वम् उपनिषदः पूर्वम् उपासना उपदिष्टा। उपासना प्रसंगे लोकप्राप्तेः वैशिष्ट्यमुच्यते, लोकपालकत्वप्राप्तेर्वैशिष्ट्यमुच्यते। यो मनुष्यः भूलोके वसति, भूलोकभोगान् अनुभवति, तस्य एतदपेक्षया उत्तमभोगाः सन्ति इति उपदिश्य तदर्थं साधनमप्युपदिश्यते। तेन तत्साधनमनुष्ठाय तत्तत् लोकं गत्वा तत्तत् लोकं प्राप्य तत्तत् भोगान् अनुभविष्यति इति। किन्तु अयं तु इहलोक परलोक लोकपालत्वादपि विरक्तः। इहलोकभोगात् परलोकभोगात् तत्तत् पालकत्वभोगादपि विरक्तः। तादृशविरक्तः एव केवलं ब्रह्मात्मानम् इच्छेत्। सर्वेभ्यः सर्वलोकेभ्यः ब्रह्मलोकपर्यन्त यस्य वैराग्यमस्ति स एव ब्रह्मविद्यायाम् अधिकारी इति सर्वत्र उच्यते। वेदान्ते यो ब्रह्मलोकादपि ब्रह्मलोकपर्यन्त सुखभोगाद् विरक्तः, न केवलं मनुष्यलोकाद् विरक्तः, ब्रह्मलोकपर्यन्त सर्वविधभोगाद् विरक्तः, स एव अधिकारी। एवं किल। अतएव अन्यलोकानां लोकपालकत्व अनुभवानां च अनित्यत्वमुच्यते, दोषाः उच्यन्ते। येषां मनुष्यलोकादेव वैराग्यं न जातं, ते आदावेव ब्रह्मलोकनिन्दा क्रियते चेत् स्वर्गलोकनिन्दा। येषु दिनेषु जनाः मनुष्यलोकभोगे एव रक्ताः सन्ति। लौकिकाः मनुष्यलोकसुखभोगेषु आसक्ताः सन्ति। स्वर्गसुखार्थं मनुष्यलोकसुखत्यागं कुर्यात्, किञ्चित् वैराग्यपूर्वकं धर्ममनुतिष्ठेत्। मनुष्यलोकसुखात् किञ्चित् वैराग्ये जाते सति परलोकसुखाय त्यागं कृत्वा, वैराग्यमित्युक्ते किमुच्यते, विशेषसुखार्थं स्वर्गसुखार्थं मनुष्यभोगान् किञ्चित् वा परित्यज्य धर्माचरणे किमुच्यते उद्युक्तो भवति। धर्माचरणे कथमुद्युक्तो भवति? किञ्चित् इहलोकसुखं परित्यज्यैव धर्माचरणे उद्युक्तो भवति, अधर्माचरणं त्यक्तुमिच्छति। अतएव आदौ स्वर्गलोके स्वर्गसुखे आसक्तिं प्राप्नुयात्। स्वर्गलोक आसक्त्या किं भवति? अत्र भूलोके अधर्मं परित्यजति, इहलोकसुखं च किञ्चित् परित्यजति। अधर्मं सर्वथा परित्यजति, इहलोकसुखं च किञ्चित् परित्यज्य परलोकसुखार्थं प्रयतते। आदौ स्वर्गलोकसुखे आसक्तिं जनयेत् जनेषु,
तेन किं भवति एवं कृते सति स्वर्गसुखं प्राप्स्यसि अत एव एवं कुर्यात् एवम् अधर्मं त्यजेत् धर्ममेव आचरेत् धर्मे अपि कुत्रचिदपि दोषं न कुर्यात् दोषे सति स्वर्गं नायाति एवं सुखासक्तिर्यस्य भवति तसः धर्माचरिष्णुः धर्माचरणपरायणो भवति आदौ धर्माचरणपरायणाः न भवन्ति येषु दिनेषु धर्माचरणे आसक्तिर्दृश्यते किन्तु तेभ्यः आदौ ब्रह्मलोकपर्यन्तात् वैराग्यं ब्रह्मलोकस्य नित्यत्वं ब्रह्मलोकवासिनोऽपि संसारिणः इति एवम् उपदिष्टे किं भवति आदौ मनुष्यलोकसुखादेव वैराग्यं न जातं धर्मे प्रवृत्तिः न जाता धर्मे आसक्तिः प्रवृत्तिः नोत्पन्ना तादृशजनेभ्यः साक्षादेव ब्रह्मलोकनिन्दा क्रियते तदा किं भवति ब्रह्मलोकं स्वर्गादिकं निन्दित्वा ब्रह्मलोकसुखं ब्रह्मलोकभोगं स्वर्गलोकभोगादिकं निन्दित्वा किं कुर्वन्ति मनुष्यलोकसुखेषु रता भवन्ति एवमेव दृश्यते श्रेष्ठसुखस्य प्रशंसया अधोलोकसुखं मनुष्यलोकसुखं त्यक्तुं सिद्धो भवति तदर्थम् उपदेशः अत्र प्रयोजनमपेक्ष्य प्रयोजनार्थं शास्त्रं नोपदिश्यते केवलं शास्त्रं ज्ञानं एल्लर्गे सर्वेषां ज्ञानं सर्वेषां वेदज्ञानं सर्वेपि पठन्तु सर्वेषाम् उपनिषद्ज्ञानं साक्षात् माण्डुक्यमेकमेव पठन्तु न किञ्चिदस्ति सर्वेपि नास्तिकाः सञ्जाताः सर्वेभ्यः माण्डुक्यमात्रम् उपदिश्यते चेत् यो भोगं त्यक्तुं न सिद्धः सुखमपि भोगमपि त्यक्तुं न सिद्धः धर्ममपि आचरितुं न सिद्धः अधर्मं त्यक्तुमपि न सिद्धः तादृशाय आदौ एव माण्डुक्योपनिषद् उपदिश्यते सो उभयभ्रष्टो भवति तदेव दृश्यते येषु दिनेषु कुत्रचिदपि सद्गुणाः न सन्ति वैराग्यं नास्ति केवलं सर्वं त्यक्त्वा नास्तिकवत् जीवन्ति केवलं सुखार्थं किमपि भोगान् सम्पाद्य सर्वं मिथ्या इति मत्वा सुखभोगे रताः दृश्यन्ते जनाः अत एव एवं न कुर्यादिति सामान्यजनाः अधर्मं परित्यज्य धर्मार्थं स्वर्गसुखार्थमेव कर्मणि रताः भवेयुः सामान्यजनाः सर्वे अपि स्वर्गसुखे आसक्ताः सन्तः आदौ स्वर्गसाधनम् अनुतिष्ठेयुः ततोपि विरक्ताः स्वर्गसाधनं न त्यजन्ति स्वर्गसाधनं स्वधर्माचरणं तु स्वधर्माचरणं तत् स्वधर्माचरणमपि निष्कामतया कुर्वन्तो उपासनं कुर्वन्ति केचिदेव ब्रह्मलोकप्राप्तये सामान्यानां कृते स्वर्गसाधनं कर्म नित्यकर्म धर्मः सर्वेषां कृते धर्मोपदेशः तेष्वपि किञ्चित् परिपक्वजनानां कृते ब्रह्मलोकोपदेशः यो ब्रह्मलोकसाधनम् अनुतिष्ठति ब्रह्मलोकेच्छुः सोऽपि धर्मं न त्यजति धर्मं निष्कामतया आचरति किन्तु धर्मेण सह उपासनां किं करोति समुच्चयति नो अल्ल ಅದಕ್ಕೇನು ಹೇಳ್ತಾರೆ ಉಚ್ಚಯ ಪದಕ್ಕೇನು ಸमुच्चिनोति उच्चयति अल्ल समुच्चिनोति धर्ममाचरन् धर्मं निष्कामतया आचरति तेन सह उपासनामपि समुच्चिनोति चिनोति धातु चिनोति चिनुतः चिन्वन्ति अत एव सर्वैः धर्मः आचर्यते लौकिकानां स्वर्गमेव साधनं तदर्थं नित्यकर्माणि अनुष्ठातव्यानि ब्रह्मलोकप्राप्तये तान्येव नित्यकर्माणि निष्कामतया अनुष्ठितव्यानि
ఇక వేదాంతిన సర్వేభ్యః విరక్తః బ్రహ్మలోకపర్యంతేభ్యः యో విరక్తో భవతి సో అపి వేదాంతి అపి నిత్యకర్మాణి నిష్కామతయా అనుతిష్టతి కిమర్థం అంతఃకరణశుద్ధ్యర్థం అత ఏవ నిత్యకర్మాణి సర్వైరపి అనుష్ఠాతవ్యాని అనుష్ఠేయాని లౌకికైః కర్మఫలార్థం స్వర్గార్థం బ్రహ్మలోకేచ్ఛుభిః అపి తత్ బ్రహ్మలోక ఫలప్రాప్త్యర్థం వేదాంత జిజ్ఞాసుభిరపి అంతఃకరణశుద్ధ్యర్థం అనంతరం చ యో శుద్ధాంతఃకరణః శుద్ధాంతఃకరణः స సన్యాసీ వా భవేత్ అథవా గృహస్థః భవతి చేత్ తదపి లోకసంగ్రహార్థం నిష్కామతయా కర్మాణి ఆచరేత్ లోకసంగ్రహార్థం సన్యాసీ వా భవేత్ అథవా గృహస్థశ్చేత్ నిష్కామేన వా కర్మాణ్య ఆచరేత్ ఏవం స్వధర్మాచరణం సర్వేషాం విహితం అయం తు నిశ్చయః అల్లవే కింటు ఏషు దేశేషు ఏషు దినేషు స్వధర్మకర్తారः నిత్యకర్మ అనుష్ఠాతారः కే దృశ్యంతే వేదాంతినः సర్వేపి వేదాంతివత్ భాషంతే వయం వేదాంతినः ఇతి సర్వం కర్మ పరిత్యజంతి కింటు వేదాంతిభిः కర్మ పరిత్యక్తవ్యం ఇతి కుత్ర అస్తి ఆదౌ కర్మ విజ్ఞాయ కర్మశాస్త్రాణి అధీత్య కర్మశాస్త్రాణి పూర్వమీమాంసా అధ్యేతవ్య అథవా ధర్మశాస్త్రం వా అధ్యేతవ్యం ధర్మశాస్త్రం మన్వాదిశాస్త్రం అథవా ధర్మసింధు వా అధ్యేతవ్య మనుస్మృతి వా అథవా ధర్మసింధు వా అధీయ తదుక్తకర్మాణి అనుష్ఠాతవ్యాని నిత్యకర్మాణి ఏషు దినేషు సర్వేషాం కిం కర్మ సాధనం కిం ఇత్యుక్తే ధర్మసింధుం పఠిత్య తదుక్తకర్మాణి అనుష్ఠాతవ్యాని సర్వైరనుష్ఠాతవ్యాని అయం ఇదం జీవనం అయం చ ధర్మః సర్వేషాం హిందూనాం అయం ధర్మః తతో విరక్తశ్చేత్ నిష్కామతయా ధర్మమాచరతి వేదాంతిశ్చేత్ అంతఃకరణశుద్ధ్యర్థమాచరతి విరక్తశ్చేత్ సన్యాసం వా గృహ్ణాతి అథవా తాన్యేవ కర్మాణి లోకసంగ్రహార్థం అనుతిష్టతి కింటు సర్వత్ర త్యజ్యతే ఉభయభ్రష్టాः భవంతి స్వర్గమపి నాయాతి వేదాంతినోపి న భవంతి వేదాంతస్య అధ్యయనకాలే అయం విషయः అసకృత్ స్మారయితవ్యः విద్యార్థిభ్యः నో చేత్ వేదాంత గ్రంథాన్ పఠన్నేవ పఠనరతః కర్మాణి త్యజతి ఏవ అత్ర కర్మ న త్యక్తవ్యం సన్యాసినామపి సధర్మో భవత్యేవ స్వధర్మ ఇత్యుక్తే వైరాగ్యమేవ ప్రధానధర్మः ఇంద్రియ నిగ్రహ పూర్వకం ఆధ్యాత్మిక గుణానాం అభ్యాసః వేదాంత విచారశ్చ వేదాంత విచారः వేదాంత గ్రంథస్య అధ్యయనం ఆత్మచింతనం తత్ర కిమస్తి అధ్యాసత్యాగः అధ్యాసస్య త్యాగः ఆత్మని అవస్థానం బ్రహ్మసంస్థత్వం ఇచ్యతే బ్రహ్మసంస్థత్వమేవ సన్యాసినాం ప్రధానధర్మः తదర్థం ఇంద్రియమనోనిగ్రహः అవశ్యమపి శమదమాది ఇత్యుక్తే ఇంద్రియనిగ్రహः మనోనిగ్రహ ఏవ ప్రధానధర్మः అత ఏవ ధర్మः సర్వేషాం అస్త్యేవ సధర్మత్యాగే సతి పతనం భవతి సర్వేషాం ఇతి అస్తు అత్ర దేవానామపి సంసారో అస్తి ఇతి కిమర్థముచ్యతే దేవాః న పూజయితవ్యాః ఇతి నార్థః అత్ర పశ్య దేవానాం సంసారిత్వ కథనేన కిం భవతి దేవానాం సంసారిత్వ కథనేన ఆదౌ దేవాః లౌకికశ్చేత్ స్వర్గప్రాప్తిమిచ్చతి దేవేభ్యః ఏవ కర్మఫలమిచ్చతి యో దేవేభ్యः కర్మఫలమిచ్చతి స అవశ్యం
तेन अवश्यं देवाः पूजयितव्याः। अत्र देवानां निन्दा किमर्था इत्युक्ते देवताप्राप्त्या स्वर्गसुखेभ्यः विरक्तश्चेत् ब्रह्मलोकं प्राप्नुयात्। ब्रह्मलोकादपि विरक्तश्चेत् वेदान्ती भवेत्। तदापि यो ब्रह्मलोकात् विरक्तोपि निष्कामतया यो ब्रह्मलोकात् विरक्तोपि देवान् पूजयेत्। अदु बृहदारण्यकोपनिषदि देवाः विघ्नमाचरन्ति इति प्रथमाध्याये चतुर्थब्राह्मणे दशममन्त्रे उच्यते। देवाः विघ्नमाचरन्ति इति तदधिकृत्य अतिविस्तरेण चर्चा कृता तत्र भाष्यकारेण। यो देवलोकादपि विरक्तः सोऽपि देवान् पूजयेत्। सो देवलोकात् विरक्तः देवताभावादपि विरक्तः। देवताभावम् इत्युक्ते देवतात्मभावः। अत्र देवतात्मभावः निन्द्यते। देवतात्मभावः निन्द्यते कुतः? देवतात्मभावप्राप्त्या संसार एव भवति। कुतः? तत्रापि अशनाया पिपासे भवतः अनित्यत्वम् अस्ति। एवं देवतात्मभावप्राप्त्या अपि संसारः न नश्यति, तस्मात् विरक्तो भवेत्। विरक्तः इत्युक्ते को अर्थः? अत्र पश्य, देवता निन्दायाः प्रयोजनं किं, तात्पर्यं किं? देवता निन्दायाः प्रयोजनं देवतासु अनादरं कुर्यात्, देवेषु अनादरं कुर्यात् न। देवतात्मभावप्राप्त्या संसारो न नश्यति इत्युक्ते युक्ते अपि देवतात्मभावं यो नेच्छति सोऽपि देवान् पूजयेत्, स्वकर्म अनुतिष्ठेत्, स्वकर्म आचरेदेव। अयं सूक्ष्मार्थः अत्र नोक्तः। कुत्रचिदेव भाष्ये बृहदारण्यकभाष्ये उक्तम्, असकृन् नोक्तम्। अयं विषयः असकृद् उपदेष्टव्यः। किं तत्? कोऽयं विषयः असकृत् उपदेशमर्हति? यो देवतात्मभावं नेच्छति सोऽपि निष्कामतया देवान् पूजयेत्, स्वकर्माणि आचरेत्। किमर्थं? तेन निष्कामतया आचरिते सपि मनसः शुद्धिर्भवति, इन्द्रियमनसां निग्रहो जायते। देवानां प्राप्तिः द्विविधा भवति, त्रिविधा भवति। देवानां पूजा त्रिविधप्रयोजनाय भवति। एकः देवैर्दत्तभोगार्थं स्वर्गप्राप्त्यर्थं। देवाः सुखभोगान् ददति, देवैर्दत्तसुखभोगार्थं कर्म क्रियते, एकं प्रयोजनं। द्वितीयं देवतात्मप्राप्तिः। देवलोके अपि देवतात्मप्राप्तिः, ब्रह्मलोकं गत्वा देवताभावं प्राप्नोति। तृतीयञ्च यो देवताभावं नेच्छति तेनापि इन्द्रियमनोनिग्रहार्थं देवताभावं नेच्छति, ब्रह्मलोकं नेच्छति, ब्रह्मलोकादपि वैराग्यम् इच्छति। ब्रह्मलोकात् वैराग्यं कथं जायते? इन्द्रियमनस्सु निग्रहं प्राप्नुयात्। इन्द्रियमनस्सु यो निगृहीतेन्द्रियः, इन्द्रियमनांसि निगृह्यैव अंतर्मुखी भूत्वा वेदान्तविचारे रतो भवति। तत् वेदान्तविचारे निमग्नतायै रतायै वेदान्तविचारकरणाय अंतर्मुखी भवेत्। अंतर्मुखत्वाय वैराग्यं प्राप्नुयात्, इन्द्रियमनसां निग्रहं च प्राप्नुयात्। निग्रह कथं जायते? निग्रह कथं जायते? पुनरपि देवतानाम् आराधनेनैव इन्द्रियनिग्रहो जायते। अत्र पश्य, यो वैराग्यमिच्छति, इन्द्रियमनसां निग्रहमिच्छति, सोऽपि इन्द्रियमनसां निग्रहमिच्छति, सोऽपि देवान् पूजयति, कर्म अनुतिष्ठति। अयं बौद्धधर्मात् अस्मद्धर्मस्य वैदिकधर्मस्य अयं विशेषः।
स्वधर्माचरणे देवानां पूजा भवति, देवाराधनं भवत्येव। देवाराधनेन निष्कामतया देवाराधनेन किं भवति? स्वर्गसुखं नेच्छति, देवतात्मप्राप्तिमपि नेच्छति, तथापि इन्द्रियमनसां निग्रहप्राप्तयेपि देवानाम् अनुग्रहः अपेक्षितः। इन्द्रियमनसां निग्रहार्थं कर्माण्यपेक्षितानि। बौद्धाः मन्यन्ते अंतःकरणशुद्ध्यर्थम इंद्रियमनसां निग्रहार्थम साक्षात् संन्यासः एव। भगवद्गीतायाः 18 अध्याये आदौ प्रथम 5 श्लोकेषु अयमेव विचारः कृतः। सांख्याः मन्यन्ते यो कर्मफलं नेच्छति स कर्माणि सर्वथा परित्यजेत्, स कर्माणि नानुतिष्ठेत्, कर्माणि केवलं कर्मफलार्थं, कर्माणि केवलं कर्मफलार्थं, यो कर्मफलं नेच्छति कर्मफलात् विरक्तः स कर्माणि सर्वथा परित्यजेत् सन्यासी भवेदिति। इदं तु सांख्यमतं, बौद्धमतमपि सांख्यानुयायित्वात् तेषामपि एतद् मतं। यो कर्मफलं नेच्छति स सन्यासी एव भवेदिति। किन्तु वैदिकमते त्रिविधप्रयोजनमस्ति कर्मणां। कर्मफलार्थं कर्माणि अनुष्ठीयन्ते, उपासनेन समुच्चयार्थं कर्माणि अनुष्ठीयन्ते। उपासनाफलं किम्? उपासनाफलं देवतात्मभावः। देवतात्मभावार्थमपि अंगत्वेन कर्माणि अनुष्ठीयन्ते। देवतात्मभावार्थं उपासनायापि उपासनस्य समुच्चयार्थमपि कर्माणि अनुष्ठीयन्ते। तृतीयञ्च अंतःकरणशुद्ध्यर्थम इंद्रियमनसां निग्रहार्थमपि कर्माणि अनुष्ठीयन्ते। मनसः एकाग्रता प्राप्त्यै इंद्रियमनसां निग्रहाय। अत एव वैदिकधर्मे कर्मणां प्रयोजनम् अंतःकरणशुद्धिः, इंद्रियमनसां निग्रहः, मनसः एकाग्रता च। बौद्धादयो मन्यन्ते इंद्रियमनसां निग्रहाय एकाग्रता प्राप्त्यै च कर्म अनपेक्षितं संन्यास एव। संन्यासस्तु तदुत्तर साधनं, निग्रहानन्तरं संन्यास साधनम्। इंद्रियमनसां निग्रहानन्तरं संन्यासो भवति, निग्रहात् पूर्वं न भवति इति वैदिकैरुच्यते। अयं तु वैदिकानां वैशिष्ट्यं पश्य। भगवद्गीतायाम् एतदेव उक्तं। श्रीकृष्णस्योपदेशः, श्रीकृष्णोपदेशः, बुद्धस्य उपदेशः, तत्र भेदं पश्य। यज्ञदान तपःकर्म न त्याज्यं कार्यमेव तत्। कुतः? यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् इति ब्रूते। यज्ञः दानं तपः, यज्ञः दानं तपः, एतत्त्रयं कर्माणि, एतत्त्रयं कर्म उच्यते। ते मन्यन्ते कर्म त्यक्तव्यमेव, कर्म त्यक्तव्यमेव। इंद्रियमनसो निग्रहार्थं कर्म त्यक्तव्यं। किन्तु वैदिकैरुपदिश्यते इंद्रियमनसां निग्रह। कुतः? देवानाम् आराधनेन ते देवाः इंद्रियनिग्रहं मनोनिग्रहं ददति। देवाः इंद्रियमनसां निग्रहं देवाः एव अनुगृह्णन्ति। देवानाम् अनुग्रहेणैव इंद्रियमनसां निग्रहो जायते इत्युच्यते। बृहदारण्यकभाष्ये देवाः विघ्नमाचरन्ति इत्यस्मिन् वाक्यस्य व्याख्यानावसरे भाष्यकारैरयमेव विषयः विस्तरेण विचार्य निश्चयः कृतः। निष्कामेनापि
तेषाम् अनुग्रहेणैव इन्द्रियमनसां निग्रहो जायते। इदं वैशिष्ट्यम्। अस्मदीयाः सर्वे अपि कर्माणि परित्यज्य केवलं वेदान्तं पठन्ति, यथा कालेज् अध्ययनवत्। आधुनिक विद्यालय अध्ययनं किम् अध्ययनमात्रम् अस्ति, तत्र इन्द्रियनिग्रहं मनोनिग्रहः किमुच्यते अनुशासनादिकं नोच्यते। शमदमादयः गुणाः उपदिश्यन्ते केवलं ग्रन्थपठनमेव। केवल ग्रन्थपठनमेव साधनमिति कुत्रापि नास्ति अस्मत् शास्त्रेषु। आधुनिकविद्यालये उच्यते केवलं ग्रन्थपठनेनैव महान् भवति, केवलं ग्रन्थपठनेन असुरो भवति। अस्मत् शास्त्रमुच्यते केवलं शास्त्रज्ञानेन इन्द्रियमनसां निग्रहाभावे केवल शास्त्रज्ञानेन असुरो भवति, राक्षसो भवति। किन्तु येषु दिनेषु विद्यालयेषु तथैव अस्ति, केवलं ज्ञानं तावदेव। अत एव विद्यालयाः असुरत्वप्रापकसाधनानि अभूवन्। असुरत्वप्रापकसाधनानि अभूवन्। विद्यालयानां परिवर्तनं भवेत्, विद्यालयानां परिवर्तनं न भवेत्, तत्र किमपि सद्गुणाः सदाचाराः न किमपि उच्यन्ते, न किमपि उपदिश्यन्ते इति सर्वत्र यद्यपि परिवादः दृश्यते, कंप्लेंट, परिवादो नाम परिवादः सर्वत्र दृश्यते। आक्षेपोऽपि शक्यते कर्तुम्। आपत्तिः अब्जेक्शन्, आक्षेपः आपत्तिः सर्वत्र उत्थाप्यते। अहो आधुनिकविद्या तु असुरीकरणमस्ति, तत्र इन्द्रियमनोनिग्रहः सदाचारः सद्गुणाः नोपदिश्यन्ते, केवलं विद्यया असुरा भवन्ति इति असकृदुक्तेपि अस्मत् विद्यालयाः दिनदिनं किं भवन्ति, केवलं धनसम्पादनाय व्यापाराय इव क्रियन्ते। अंकाः कति आयान्ति, बुद्धेः एव तीक्ष्णतापादनं, बुद्धेः तीक्ष्णतापादनं। यथेष्टाचरणं यथेष्टविचारोऽपि यथेष्टचिन्तनं परिशोधनाय अनुकूलो भवति इति। शोधनमुच्यते, शोधः उच्यते, रिसर्च् किमुच्यते कन्नड भाषायां? शोधः वा शोधनं वा परिशोधनं वा? ओके, अस्तु। येषु दिनेषु विदेशेषु एवमस्ति, शोधनाय चञ्चलबुद्धिरेव भवेत्। यो चञ्चलबुद्धिः स एव शोधयित्वा किमपि नूतनम् अन्विष्य प्राप्नोति। अत एव चञ्चलबुद्धिरपेक्षिता, समाहितबुद्धिः निगृहीतबुद्धिरनपेक्षिता इति। यो निगृहीतबुद्धिः यो समाहितबुद्धिः स नूतनं किमपि नान्विष्यति। अत एव चञ्चलबुद्धिः अनुगृहीतबुद्धिरेव अपेक्षिता नूतन अन्वेषणाय इति येषु दिनेषु उच्यते। नूतन आविष्कारः कथं भवति? आवश्यकतायां सत्यां भवति। आवश्यकता कथं भवति? यत्किञ्चित् नूतनं सृजेत्। नूतनस्य सर्जनाय केवलं चञ्चलचित्तो भवेत्, समाहितचित्तो न भवेत्। अत एव सर्वेपि विद्यार्थिनः असुरीभूताः, असुरीकृताः। असुरत्वमेव असलु विद्यालयस्य प्रयोजनम्।
विद्यालयस्य प्रयोजनं किम्? असुरान् विदद्यात्, असुरान् विदद्यात् इति अस्तु नाम। अत एव अत्र सर्वै अस्मत् वेदशास्त्रेषु उच्यते, यो इन्द्रियमनसां निग्रहवान्, इन्द्रियमनसां निग्रहवान् तस्य बुद्धिः सूक्ष्मा भवति, स एव अन्वेषणं कर्तुं शक्नोति। तत्त्वस्य अन्वेषणं वा, लौकिकपदार्थानां तत्त्वं वा, अथवा आत्मपदार्थानाम् अध्यात्मपदार्थानां तत्त्वं वा। अध्यात्मपदार्थानां तत्त्वं, लौकिकपदार्थानां तत्त्वम्, अथवा आदिदैविकदेवादिरूपाणां तत्त्वम्। आदिभौतिक, आदिदैविक, आध्यात्मिक त्रिषु क्षेत्रेषु अन्विष्य नूतनम् आविष्कुर्यात्। त्रिषु अपि क्षेत्रेषु अन्वेषणाय आदिभौतिकम्, आधुनिकविद्यायां सर्वत्र आदिभौतिकमेव अस्ति। किन्तु अस्मत्शास्त्रे न केवलम् आदिभौतिकविषये अन्वेषणम्, आदिदैविकेषु अपि। आदिदैविक इत्युक्ते लोकः, लोकसाधनं, कर्माणि, तत्तत् देवतारूपं च। तत्तद्देवतास्वरूपं, देवतागुणाः, देवता अनुष्ठानं, साधनं, तत्र च कर्माणि एवम्। अत एव आदिदैविक अन्वेषणम्, आध्यात्मिकगुणानाम्, आध्यात्मिकतत्त्वानाम् अन्वेषणम् इत्युक्ते न केवलम् आत्मतत्त्वस्य, मनसाम् अपि आध्यात्मिकगुणानाम्, आध्यात्मिक अनुभवानां गुणानाम् अन्ततो गत्वा आत्मस्वरूपं च। एतत् सर्वम् अध्यात्मक्षेत्रे भवति, अध्यात्मक्षेत्रे अन्तर्भवति। अत एव अध्यात्मक्षेत्रे अन्वेषणाय, आदिदैविकक्षेत्रे अन्वेषणाय, आदिभौतिकक्षेत्रे अन्वेषणाय, यत्र कुत्रचिदपि अन्वेषणाय इन्द्रियमनसां निग्रहमपेक्षितम्। आयुर्वेदशास्त्रं तु आदिभौतिकशास्त्रं। प्रजापालनम् अपि आदिभौतिकशास्त्रमेव। अस्मत् आयुर्वेदशास्त्रे, राजनीतिशास्त्रे, अर्थशास्त्रे पुनः विज्ञानशास्त्रे, आयुर्वेदं तु विज्ञानम्, उभयत्रापि इन्द्रियमनोनिग्रहोपदेशः दृश्यते। आयुर्वेदशास्त्रस्य अध्ययनाय, अन्वेषणाय च इन्द्रियमनसां निग्रहः, मनसः शुद्धिः, पक्षपातराहित्यं तत्र अपेक्षितत्वेन उपदिश्यते। अन्वेषणाय पक्षपातराहित्यम्, अनप्रेजुडिस्ड माइंड अपेक्षितमिति तत्र उच्यते। विज्ञानस्य अध्ययने, अध्यापने अपि निग्रहो अपेक्षितः, सद्गुणाः अपेक्षिताः। पुनः अर्थशास्त्रस्य अध्ययनम्, अर्थशास्त्रस्य आचरणं, राजा, मन्त्री, तस्य सेवकाः, तस्य राजपुरुषाः, आफीसर्स्, अधिकारिणः सर्वैरपि इन्द्रियमनसां निग्रहो भवेत्, पक्षपातरहितो भवेत्। इन्द्रियमनसां निग्रहवन्तो भवेयुः, पक्षपातरहिताः भवेयुः, ते एव पालनसमर्थाः भवन्ति इति। आदिभौतिकशास्त्राणाम् अध्ययनार्थमपि इन्द्रियमनसां निग्रहः, सदाचारः, सद्गुणाः उपदिष्टाः अस्मत्शास्त्रे। अर्थशास्त्रं पश्य, आदौ उच्यते वृद्धोपसेवा, चाणक्येन उच्यते। इन्द्रियनिग्रहः, मनोनिग्रहः, वृद्धोपसेवा भवेत् तत्र। स एव अर्थशास्त्रम् अध्येतुं शक्नोति, अधीत्य च तदाचरितुं शक्नोति, अनुष्ठाय च तत्फलमपि प्राप्तुं शक्नोति। राजा, पालको तथैव भवेत्, निगृहीतेन्द्रियः, यतचित्तः यतेन्द्रियो भवेत्। यत इत्युक्ते नियत। अर्थशास्त्रस्य अनुष्ठानाय, अध्ययनाय, अनुष्ठानाय, आयुर्वेदादि विज्ञानानाम् अध्ययने अपि
इंद्रियमनसां निग्रहो सदाचारः सर्वत्रास्ति। तमोगुणं त्यजेत रजोगुणमपि त्यजेत सात्विको भवेत्। किन्तु येषु जनेषु विद्यालयेषु किमर्थं चञ्चलबुद्धिरेव अन्वेष्टुं शक्नोति इत्युच्यते। अयमेव असुरबुद्धिः, इयमेव असुरबुद्धिः। अस्मत् शास्त्रानुगुण्येन विद्यालयाः न प्रवर्तन्ते। अस्मत् शास्त्राणि विहाय विदेशी वैदेशिक उपदेशं श्रुत्वा तदेव अनुतिष्ठन्ति। सी द वेस्टर्न यूनिवर्सिटीಸ್ ಏನು ಹೇಳ್ತವೆ? He should be restless. A restless person alone can invent, can discover new. ನೋಡಿ ಪಶ್ಯ ಚಂಚಲ ಬುದ್ಧಿ ರೆಸ್ಟ್ಲೆಸ್ ಪರ್ಸನ್, ಅಸಮಾಹಿತ ಬುದ್ಧಿ ಚಂಚಲ ಬುದ್ಧಿರೇವ ಕಿಮಪಿ ಅನ್ವಿಷ್ಯ ನೂತನಮ್ ಆವಿಷ್ಕರೋತಿ ಇತಿ ತೇಷಾಂ ಅಭಿಪ್ರಾಯಃ। ಚಂಚಲ ಬುದ್ಧಿಃ ಆವಿಷ್ಕರ್ತುಂ ಶಕ್ನೋತಿ। अथैव विद्यालयाः विद्यालयेषु सदाचारः लुप्तप्रायः। अस्तु, अत्र देवानां संसारित्ववर्णनं किमर्थम्? न तु देवानां अर्चनस्य त्यागाय। ಅದು ನೋಡಿ, ಇದಂ ತಾತ್ಪರ್ಯಂ ಕುತ್ರಚಿದಪಿ ಸ್ಪಷ್ಟಂ ನೋಚ್ಯತೆ ಕ್ವಚಿದೇವ ಅನ್ಯತ್ರ ಉಚ್ಯತೆ, ಕಿಂತು ದೇವಾನಾಂ ನಿಂದನ ಕಾಲೇ ಏವ ಸ್ಪಷ್ಟಂ ಬ್ರೂಯಾತ್। ಯತ್ರ ಯತ್ರ ದೇವಾನಾಂ ನಿಂದನಂ ಭವತಿ, ಯತ್ರ ಯತ್ರ ಕರ್ಮಣಾಂ ನಿಂದಾ ಭವತಿ, ತತ್ರೈವ ವದೇತ್ ಕರ್ಮಣಃ ವಿವಿಧ ಪ್ರಯೋಜನಾನಿ ಉಕ್ತ್ವಾ ಅಸ್ಯ ನಿಂದಾಯಾಃ ತಾತ್ಪರ್ಯಂ ಕಿಮಿತಿ ತತ್ರೈವ ಬ್ರೂಯಾತ್। तेन निंदायाः तात्पर्यं गृहीत्वा अन्य प्रयोजनाय तदेव कर्म आचरति, तमेव देवपूजादिकम् आचरति। अन्य प्रयोजनाय आचरति, एकं प्रयोजनं अन्य प्रयोजनं निंद्यते चेत् तत् निंदितं प्रयोजनं त्यक्त्वा अनिंदितं तत्र आचरति। निंदितं प्रयोजनं त्यक्त्वा अनिंदितम् आचरति। अतएव कर्मनिंदा कर्मणां निंदा यत्रास्ति तत्रैव किमर्थं निंद्यते, निंदायाः प्रयोजनं किम् इति स्पष्टतया वक्तव्यम्। अस्य अनुक्तत्वादेव येषु दिनेषु देवादीनां निंदा, कर्मणां निंदा, सदाचारस्य निंदा, नित्यकर्मणां निंदा, केवलं वैराग्यनाम्ना सर्वकर्मणाम् आचाराणां देवादिपूजनानाम् अनुष्ठानानां सर्वत्र निंदा दृश्यते। अतएव धर्मसिन्धु नाम कश्चन ग्रन्थः अस्तीति बहवो न जानन्ति। आधुनिक विद्यार्थिनः बहवो न जानन्ति। बहवो जानन्ति चेदपि कदाचित् न दृष्टः, कदाचित् न पठितः स ग्रन्थः, कदाचित् न पठितः। संदेहे सति कदाचिदपि परामृष्टः किं स ग्रन्थः। संदेहे सति कं पृच्छेत्, कं ग्रन्थम् अवलोकयेत्, कुत्र अस्ति? येषु दिनेषु कुत्रापि अवलोकनमस्ति? विद्यार्थिनः कुत्रापि अवलोकयन्ति धर्मसिन्धुम्? अवश्यं धर्मसिन्धुम् अवलोकयेयुः। ओ अयं नियमः इति यदा जानन्ति, नियमं जानन्ति, तदैव अनुष्ठानाय किञ्चित् वा प्रयतन्ते। नो चेत् अजानन् कथं प्रयतन्ते? लौकिकजीवनमेव अन्यान् दृष्ट्वा, वैदेशिकान् वा आचारात् भ्रष्टान् दृष्ट्वा तानेव अनुकुर्वन्तः तथैव आचरन्ति। अतएव आहारविहारादिषु निद्रादिषु आचरणेषु कुत्रचिदपि नियमो नास्ति। अनियताचाराः अशिष्टाचारमेव, शिष्टाचारं च न पालयन्ति, नानुतिष्ठन्ति। अयमेव दृश्यते। अतएव ये वेदान्तम् अधीयते
विद्यार्थिनः तैरपि एतद् अवश्यं ज्ञेयम्। ओह समयो जातः, अस्तु। ओ अद्य भानुवारः, अस्तु अस्तु, ओके वदामि विस्मृतं मया। अत्र देवानां निन्दा यत्र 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 निन्दा अस्ति शास्त्रीयनिन्दा, शास्त्रोक्तनिन्दा यत्र यत्र क्रियते तत्र निन्दायाः सूक्ष्मतात्पर्यं संकोचः, न तु सार्वदेशिकनिन्दा। सार्वदेशिक इत्युक्ते जनरल सामान्यनिन्दा। सामान्यनिन्दायां न तात्पर्यं, किन्तु फलविशेषे अर्थविशेषे अर्थविशेषस्यैव निन्दा, विषयविशेषस्यैव निन्दा। अन्यत्र निन्दा नास्ति, निन्दा न प्रवर्तते। इयं निन्दा अन्यत्र न प्रवर्तते, प्रत्युत अन्यत्र प्रशंसैव अस्ति। अस्मिन्नेव अर्थे एव निन्दा प्रवृत्तिः, निन्दा प्रवर्तते अप्लैस्। निन्दा प्रवर्तते इत्युक्ते निन्दा अप्लैस्। निन्दा अप्लैस् प्रवर्तते अस्मिन्नेव अर्थविशेषे नान्यत्र। निन्दायाः तात्पर्यम् अत्रैव संकोचं कुर्यात्। संकोचमित्युक्ते लिमिटेड एरिया, परिमितविषये एव तस्य तात्पर्यं। संकोचं कुर्यात् अस्मिन् विषये एव, न अन्यविषये। एवं विज्ञाय यत्र निन्दा नास्ति, यत्र निन्दा न प्रवर्तते ताम् अवश्यं श्रद्धया अनुतिष्ठेत्। श्रद्धा नश्यति निन्दायाः सूक्ष्मतात्पर्य अनवगमेन। अनवगमः अवगतः? निन्दायाः सूक्ष्मतात्पर्यस्य अनवगमेन श्रद्धा नश्यति। श्रद्धायाः नाशे तत्तत् कर्मणि तत्तत् स्वधर्म आचरणे प्रवृत्तिरपि न जायते। अत्र प्रवृत्ति आचरणं, प्रवृत्तिः अत्र आचरणं, प्रवृत्तिः तत्र अप्लिकेशन्। प्रसंगानुगुण्येन प्रवृत्तिशब्दस्य अर्थभेदो भवति। अत्र प्रवृत्ति कर्मणि न प्रवर्तते, सदाचारे न प्रवर्तते इत्युक्ते सदाचारं नाचरति इत्यर्थः, न अनुतिष्ठति इत्यर्थः। एवं निन्दायाः तात्पर्यं सूक्ष्मतया यो नावगच्छति, किं भवति तत्र? निन्दां सामान्यतया गृहीत्वा श्रद्धां नाशयति, श्रद्धां विलोपयति। श्रद्धालोपे तत्तत् आचरणे, शास्त्रोक्त आचरणे प्रवृत्तिरेव न जायते। अत एव कर्माणि त्यक्त्वा जनाः यथेष्ट आचरणपराः जाताः। यथेष्टाचरणमित्युक्ते आर्बिट्ररी, यथेष्टं यदिच्छति तत् करोति, यथेष्टाचरणम्। अस्य निवारणाय, यथेष्टाचरणस्य निवारणाय, सदाचारे प्रवर्तनाय, स्वधर्मे प्रवर्तनाय किं क्रियते? येषु दिनेषु किं क्रियते? शास्त्रोपदेशः साक्षात् गुरुमुखात् न पठन्ति, इंटरनेट मूलकात् पठन्ति। इंटरनेट मूलकेत् कश्चन गुरुरस्ति किं? गुरुः एवं सदाचार अधिकम् उपदिशति किं? ग्रन्थं स्वयं पठित्वा यत्किमपि तस्य निर्णयं करोति। अत एव गुरुमुखादेव अध्येतव्यम्, अंशतः वा अध्येतव्यम्। आदौ उपोद्घातं वा अथवा किमपि प्रवेशः, उपोद्घातानन्तरं किञ्चित् प्रवेशः, शास्त्रप्रवेशः, ग्रन्थस्य प्रवेशः, प्रथमाध्यायं वा प्रथमभागं वा यत्किमपि गुरुमुखात् अधीत्य अनन्तरभागं स्वयम् अधीयेत। किन्तु येषु दिनेषु सर्वमपि स्वयमेव पठन्ति। उपोद्घातं वा प्रवेशं वा गुरुमुखात् न अधीयते।
आदौ यद्यदपेक्षितम् आचरणं तत्र अनुबन्धचतुष्टयं वा गुरुमुखात् पठेत्। अनुबन्धचतुष्टयमेव नाधीयते येषु दिनेषु। येषु दिनेषु साक्षात् ग्रन्थं पठ्यते अनुबन्धचतुष्टयं विना। अधिकारी प्रयोजनम् एतत् सर्वं वक्तव्यम्। अधिकारी प्रयोजनं साधनं तस्य अस्य प्रयोजनं किं, तस्य अधिकारी कः, स किं किम् अस्य ज्ञानस्य अस्य शास्त्रस्य प्रयोजनं किं, तत् प्रयोजनप्राप्तये किम् आचरितव्यं, किम् अनुष्ठातव्यं, तत् साधनमपि तत्र उपदिशेत्। आदौ उपोद्घातः अनुबन्धचतुष्टयं विज्ञाय गुरुमुखात् विज्ञाय अवशिष्टग्रन्थः स्वयं पठेत्। स्वयं न पठेत्, किन्तु गुरुमुखात् अध्ययनाय अवकाशो नास्ति चेत् तथा गुरोरनुमतिं गृहीत्वा पठेत्। गुरोरनुमतिं गृहीत्वा अवशिष्टग्रन्थं पठेत्। तत्रापि सन्देहे सति पुनरपि गुरुमाश्रयेत्। सन्देहे सति सन्देहस्थलेषु पुनरपि गुरुमेव आश्रयेत्। एवम् अकृत्वा येषु दिनेषु यथेष्टं पठन्ति। अत एव आपणे ग्रन्थान् क्रीत्वा पठन्ति। आपणे ग्रन्थान् क्रीत्वा पठन्ति। ग्रन्थक्रयणे न दोषः, किन्तु ग्रन्थक्रयणं न तु स्वेन अध्ययनार्थं, किन्तु गुरुमुखात् अध्ययनार्थं ग्रन्थाः प्रकाश्यन्ते, प्रकाश्य विक्रीयन्ते। अस्मत् कार्यालयेनापि प्रकाश्य विक्रीयन्ते। किमर्थं? गुरुमुखात् अध्ययनायैव प्रकाश्यन्ते, प्रकाश्य विक्रीयन्ते, न तु स्वयमेव विक्रीय पठनाय। तस्य अनुबन्धचतुष्टयमेव न ज्ञायते। प्रेरणा श्रद्धादिकं कर्मसु प्रेरणा कथं प्राप्यते? स्वधर्माचरणे प्रेरणा कथं लभ्यते गुरोर्विना? श्रद्धादिकं कथमुत्पाद्यते? श्रद्धादिकं कथमुत्पद्यते? यो स्वयं ग्रन्थं पठितुं शक्नोति स पूर्वमेव गुरोः सकाशात् किञ्चित् अधीतवान्। स संस्कारवान् एव स्वयं पठितुं शक्नोति। संस्कारवान् इत्युक्ते गुरुकुलवासी, गुरोः श्रद्धाभक्तिमान्, शास्त्रेषु श्रद्धावान् एव। सच्चिदानन्देन्द्रस्वामिनः गुरौ शास्त्रे च श्रद्धाभक्त्यादयः पूर्वमेव आसन्। पूर्वमेव प्राप्तश्रद्धादयः तादृशः शास्त्रं स्वयम् अधीतवान्। तत्रापि गुरूणां सहवासः बहूनां गुरूणां साङ्गत्यमासीत्। तेषां साधकानां गुरूणां बहूनाम् आसीत्। यद्यपि प्रसिद्धिं गतः सच्चिदानन्देन्द्रस्वामिनः स्वयं ग्रन्थान्, स्वयं शास्त्राणि अधीतवन्तः इति यद्यपि प्रसिद्धिं प्राप्तः, तथापि तेषां बहवः गुरवः आसन्। 7 गुरवः 6 गुरवः आसन् तेषां। सर्वापेक्षया गुरवः श्रीचरणानाम् आसन्। गुरूणां साङ्गत्यं बहूनां साङ्गत्यम् आसीत् तेषां। बहूनां गुरूणां साङ्गत्यम् आसीत्। अत एव शास्त्रेषु श्रद्धादिकं न नष्टं तेषाम्। अस्तु, अत्र अग्रे गच्छामः। अशनाया पिपासाभ्याम् अत्र त्वं स्थानकरणदेवतोत्पत्तिबीजभूतं पुरुषं प्रथमोत्पादितं। तं शब्दस्य विराट् पुरुषः इति एकवचनात्वात् तत्र यथामूलं व्याचक्षते भाष्यकारः। यथामूलं तं शब्देन विराट् पुरुषं गृह्णाति। स्थानकरणदेवतोत्पत्ति बीजभूतं पुरुषं विराट् पुरुषं। बीजभूतपुरुषः देवानां बीजभूतस्तु विराट् एव। अतः विराट् पुरुषं प्रथमोत्पादितं पिण्डात्मानं। पिण्डमात्मानम् इत्युक्ते पिण्डात्मानम् इत्युक्ते पिण्डाकारः। पिण्डाकार इत्युक्ते सर्वेषां देवानां मूलरूपः। मूलरूप इत्युक्ते देवता विशेषाकारः नोत्पन्नः।
देवताविशेषस्य आकारविशेषः नोत्पन्नः आकाश आकारविशेषात् पूर्वमुत्पन्नं सामान्याकारः देवता आकारः कः विशेषाकारः विशेषाकारात् पूर्वं को आकारः आसीत् सामान्याकारः सामान्याकारः पिण्डाकारः पिण्डाकारः कुत्र अस्ति सर्वेषु देवेषु अनुवर्तते सर्वेषु देवेषु अनुगतः सः सर्वदेवेषु अनुगतः अत एव विराट् पुरुषः कुत्र अस्ति अत्र पश्य विराट् पुरुषः कुत्र अस्ति अस्मासु सर्वासु अनुगतः देवानां शरीरे अस्ति पितॄणां ऋषीणां मनुष्याणां पशुपक्षादीनां सर्वेषां शरीरे अन्तर्भवति विराट् पुरुषः कुत्र अस्मात् शरीरेषु सर्वत्र अन्तर्भवति वयमपि विराट् पुरुषस्य अवयवभूताः एव वयं मनुष्याः विराट् पुरुषस्य आकारभूताः एव विराट् पुरुषस्य अवयवभूताः एव वयम् अत एव विराट् पुरुषः सर्वेषु देवेषु ऋषिषु मनुष्येषु पशुपक्षादिषु सर्वस्य अनुगतः अंडर्लैंग अनुगतः अत एव पिण्डमात्मानं पिण्डात्मा विराट् इत्युक्ते पूर्वमासीत् देवानाम् उत्पत्तेः पूर्वमासीत् इति श्रुत्वा पूर्वमासीत् इति श्रुत्वा कश्चन अन्यः इति न मन्तव्यः विराट् पुरुषः कः वयं सर्वेपि विराट् पुरुषस्य रूप आकाराः एव वयं सर्वेपि अत एव पिण्डमात्मानम् अशनाया पिपासाभ्याम् अन्ववार्जत् अशनाया पिपासाभ्यां संयोजितवान् अन्ववार्जितम् अन्ववार्जत् इति शब्दस्य शब्दरूपं द्रष्टव्यमिति मया चिन्तितं किन्तु समयः नासीत् अत्र कैलासाश्रमं पठामि कैलासाश्रमेन किमप्युक्तम् अत्र ओ कैलासाश्रमम् इत्युक्ते अधुना स्मरामि अय्यो कैलासाश्रम तत् फोन् कर्तव्यम् अस्तु अद्य वा स्मरामि प्रतिदिनं विस्मरामि कार्यान्तरमग्नत्वात् अशनाया पिपासाभ्याम् अन्ववार्जत् अन्ववार्जत् शब्दस्य रूपं शब्दरूपम् अत्र कुत्रचित् उक्तं किम् इति प्रयति अन्यपन्त अन्ववार्जत् कुत्र अस्ति नास्ति अन्ववार्जत् प्रारम्भे अस्ति किं संसारसमुद्रे महारौरवादित् अभूत् संसारवर्णनम् अभूत् सर्वभूतानां मंत्रवर्ण अत्र अस्ति अन्ववार्जत् अन्ववार्जत् इति आनन्दगिरिणापि नोक्तः कैलासाश्रमे सामान्यतया ते वदन्ति व्याकरणशब्दः नूतनशब्दः आयाति चेत् अवश्यं तस्य व्युत्पत्तिं लिखन्ति प्रदर्शयन्ति किन्तु अत्र न प्रदर्शितः व्युत्पत्तिर्न प्रदर्शिता अस्तु अहमेव अन्विष्य वक्ष्यामि श्वो वक्ष्यामि अत एव अशनाया पिपासाभ्याम् अन्ववार्जत् इति अनुगमितवान् संयोजितवान् इत्यर्थः तत् अन्तिमवाक्यं पठित्वा समापयामि तस्य कारणभूतस्य अशनायादिदोषवत्वात् अत्र कारणभूतः विराडेव अशनायादिमान् यदा विराडेव अशनायादिमान् तदा देवाः अशनायादिमन्तो भवन्त्येव अशनायादिदोषः यदा विराट् पुरुषे अस्ति कारणभूते ततो जातेषु देवादिषु अस्मदादिषु स एव दोषः विद्यते एव तत् कार्यभूतानामपि देवतानाम् अशनायादिमत्वम् अस्त्येव अस्तु ताः इति अनन्तरं वाक्यं श्वो वक्ष्यामि ताः ततः अशनायादि पिपासाभ्यां पीड्यमानाः एतद् वाक्यं श्वो वक्ष्यामि ओम शान्तिः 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 हरिः ओम श्री गुरुभ्यो नमः हरिः ओम तत्सदिति अस्तु